सर्वेभ्य भागवत रस रसिकेभ्य सुप्रभातम। नारद मुनि ही सत्संगति प्राप्ति तथा च तया सत्संगत्या विवेकस्य जागृति ही इति अनयोः विषयोः विषये वदति किम वदति इति कृपया शृण्वन्तु। भाग्योदयेन बहुजन्म समर्जितेन सत्संगमं च लभते पुरुषो यदा वै अज्ञान हेतु कृतमोहमदांधकार नाशं विधाय हि तदोदयते विवेकः नाशं विधाय हि तदोदयते विवेकः। नारद मुनि ही कुमारान प्रति कथयति हे कुमारा हे कुमाराः हे ऋषयः हे मुनयः बहु जन्म समर्जितेन बहूनि जन्मानि व्यतितानि यदा भवन्ति तेषु जन्मेषु यत् अर्जितं पुण्यं भवति तर्हि बहु जन्म समर्जितेन पुण्येन भाग्यस्य उदय भवति और भाग्योदयेन सत्संगमं च लभते। बहु जन्म जन्मांतर यानि पुण्यानि संचित कर्माणि वर्तन्ते तैः कर्मभिः तैः संचित कर्मभिः तैः पुण्य कर्मभिः भाग्योदय भवति तेन भाग्योदयेन एव सत्संगमं च लभते पुरुषो पुरुषः तेन भाग्य उदयेन एव तेन पुण्येन एव सत्संगमं च प्राप्नोति तथा तया सत्संगत्या किम भवति अज्ञान हेतु कृत मोह मदांधकार नाशम। अज्ञान रूप यह मोह अस्ति अज्ञान जनित हेतु कारणम जनित अज्ञान जनितम यद मोह अस्ति मदह अस्ति अंधकार अस्ति सत्संगेन अथवा सत्संगत्या त्रयाणामपि मोह मद अंधकारादीनामपि अंधकाराणामपि नाशः भवति। यदा सत्संगत्या अथवा सत्संगेन त्रयाणां नाशः भवति अथवा त्रीणि एतानि नश्यन्ति अथवा त्रय मोह मद अंधकाराः नश्यन्ति त्रहि विवेकः उदयते तदा विवेकस्य उदयः भवति प्रादुर्भावः भवति तदा विवेकः जन्म लभते विवेकस्य उत्पत्तिर जायते विवेकस्य प्रादुर्भावः जने पुरुषे वा भवति। अत्र सत्संगति द्वारा किं न भवितुम् अर्हति इति तत्रापि सत्संगति किं न करोति पुंसा सत्संगति द्वारा किं किं न साधयितुं शक्यते सतां संगति बहु समीचीना
एकस्मिन् स्थाने अपि तत्र सन्ति अस्ति श्लोकः जाड्यं धियो हरति सिञ्चति वाचि सत्यं मानोन्नति उन्नतिं दिशति पापम् अपाकरोति चेतः प्रसादयति दिक्षु तनोति कीर्ति सत्सङ्गति कथय किन् करोति पुंसाम्। ऐसा सत्संगति जनानां मूर्खतां दूरी करोति, वाची सत्यतां सिंचति, सत्यं सिंचति। जड्यं धियो हरति सिंचति वाची सत्यं मानोन्नतिं दिशति पापम् अपाकरोति। मान सम्मानः उन्नतिं च प्रददाति, सम्मानं ददाति उन्नतिं, सम्मानं ददाति उन्नतिं च ददाति। पापम् अपाकरोति पापस्य अपाकरोति दूरीकरणं करोति। चेतः प्रसादयति मनः प्रसादयति, मनः प्रसन्नं कारयति। दिक्षु दिशासु कीर्ति तनोति, दिशासु कीर्तिं विस्तारयति। अहो सत्सङ्गति किन्न करोति पुंसां, पुंसां जनानां कृते इयं सत्सङ्गतिः किं किं न करोति, अर्थात् सर्वं साधयति। अत्र अयं भावः अत्र परिलक्षितः भवति। सर्वेभ्यः नमो नमः, नमांसि भूयांसि।